नमस्कारः स्वागतम् अत्र भवतां सर्वेषाम् अस्मिन् संस्कृतवार्ता प्रसारणे अहमस्मि सुनील जोशी सम्प्रति अद्यतनवार्ताः प्रधानमन्त्री श्री नरेन्द्र मोदी अद्य भाजपा दलस्य सांसदानां एकां कार्यशालां सम्बोधयिष्यति प्रशासनेन प्रारब्धाः निर्धनोपकारिण्यः योजनाः कथम् अनुष्ठेयाः अथ च भूम्यधिग्रहण विधेयक विषये कांग्रेस दलेन प्रशासनस्य संवर्धमानाः कट्वालोचनाः कथं निराकरणीयाः इति अधिकृत्य कार्यशालायां विचारयिष्यते विपक्षेण एतत् विधेयकं कृषकविरोधी वर्ण्यते अत्र अवधेयम् अस्ति यदद्यैव दिल्ली नगरे रामलीला मैदानक्षेत्रे कांग्रेस दलेन कृषकाणाम् एका सभा आयोज्यते विपक्षः प्रशासनं निर्धनविरोधि उद्योगजगत्समर्थकं चेति प्रदर्शयितुं सततं चेष्टते गरीबकल्याणयोजनाय इट्स इफेक्टिव इम्प्लिमेंटेशन एंड रोल ऑफ एमपीज इति नामना आयोजितायां अस्यां कार्यशालायां प्रशासनस्य निर्धनोपकारी योजनानां प्रभावशाली क्रियान्वयन विषये प्रामुख्येण विचारयिष्यते औद्घाटनिकं वक्तव्यं प्रधानमन्त्रिणा श्रीमोदिना अभिधास्यते अपरतः समापन वक्तव्यानि भाजपा दलाध्यक्षः श्री अमितशाहः प्रदास्यति अनेकैः मन्त्रालयैः समारब्धानां नैकासां हितावह योजनानां साफल्यं कथं निश्चेतव्यम् एतद्धि कार्यशालायां प्राधान्येन मन्त्रयिष्यते राष्ट्रपतिः श्री प्रणव मुखर्जी शनिवासरे न्यगादीत् यन्न्यायाधीशानां चयननियुक्तिप्रक्रियायां सर्वोत्तमा मानदण्डाः समनुष्ठेयाः न्यायपालिकायाः स्वातन्त्र्यं लोकतन्त्रार्थं परमावश्यकं प्रतिपादयता राष्ट्रपतिना श्री मुखर्जिना निगदितं यत् चयनं नियुक्तिश्च अविलम्बतया विधातव्ये परञ्चास्मिन् कर्मणि गुणवत्ता विषये नैव संधातव्यम् पटना उच्च न्यायालयस्य शताब्द समारंभावसरे समुपस्थितां सभां संबोधयन् राष्ट्रपतिः प्राबल्येन प्रत्यपादयत् यन्न्यायप्रदानस्य पुनीतं कार्यं जवीयस्यागत्या सम्पादयितुम् अशेषे राष्ट्रे न्यायालयेषु न्यायाधीशानां रिक्तेषु पदेषु सपद्येव नियुक्तिः विधेया दिल्ल्यारक्षिबलानाम् अपराधशाखया शिलातैलमन्त्रालये स्पशत्वप्रकरणे त्रयोदश जनान् विरुध्य अभियोगपत्रं प्रस्तुतम् अमुं प्रकरणम् अवलम्ब्य सोमवासरे वादश्रवणं विधास्यते जम्मू कश्मीर राज्यस्य बडगाम जनपदे एकस्य यूनः हत्याप्रकरणे द्वौ आरक्षीयभटौ निगृहीतौ राज्यप्रशासनेन अस्याः घटनायाः दण्डाधिकारिणा अन्वीक्षणम् आदिष्टम् फेड कप टेनिस क्रीडा स्पर्धा श्रृंखलायां एशिया ओसियाना द्वितीय गुल्मस्य अंत्यस्पर्धायां भारतीय कप्तानस्य सानिया मिर्जा इत्यस्याः कुशल प्रदर्शनेन भारतं फिलीपींस देशं एकांकं विरुध्य द्वाभ्यां अंकाभ्यां पराजयत अनेन भारतं अधुना एशिया ओसियाना प्रथम गुल्मं प्रविष्टम् संसदीय कार्यमन्त्रिणा वेंकैया नायडू महाभागेन निगदितं यत् प्रशासनं भूम्यधिग्रहण विधेयक विषये संसदि चर्चयितुं सन्नद्धम् अस्ति असौ अहमदाबाद नगरे अवादीत् यत् एतद् विधेयकं सर्वैः साकं व्यापक परामर्शानन्तरं प्रारूपितम् आसीत् अस्य वार्ता प्रसारणस्य अन्ते भवतो वयं दर्शयामः अमेरिका देशस्य अल्बामा विश्वविद्यालये आयोजितस्य होलिका पर्व मेलन समारंभस्य अथ च अवधानक्रियायाः कानिचित् दृश्यानि विश्वविद्यालयस्य अस्य वैदिक सभया भारते होलिकायोजनस्य एकमासानन्तरं एतत् पर्व समायोज्यते अपि च वेद मन्त्रोच्चार पुरस्सरं अवधानक्रियानुष्ठानं तत्र सुतरां लोकप्रियतां भजते Oh.
वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। अनेन सहैव सम्पन्नताम् आप्नोति संस्कृतवार्ता प्रसारणमेतत्। श्वः नूतनाः वार्ताः समुपादाय पुनरागमिष्यामः। भवेत् तावत् शुभं मङ्गलम्।